श्रीकृष्णस्तोत्र त्वं परमं धाम निरहं निरहंकृतिः निर्गुणश्च निराकार साकारस्य गुणास्वयं साक्षिरूपश्च निर्लिप्ता परमात्मा निराकृतिः प्रकृतिपुरुषत्वं च कारणञ्च तयो परं सृष्टिस्थित्यन्तविषये च देवास्त्रया स्मृताः ते त्वं दशांसवर्बीजा यस्य विवरे चाखिलं विश्वमीश्वर महावीराणमहाविष्णुः त्वं तस्य जनको विभो तेजस्त्वं चापि तेजस्वी ज्ञानं ज्ञानी च तत्पर वेदे निर्वचनीयस्त्वं कस्त्वां स्तोतिमिहेश्वरः महादेवसृष्टिसूत्रं पञ्चतन्मात्रमेव च बीजं त्वं सर्वशक्तीनां सर्वशक्तिस्वरूपकः सर्वशक्तीश्वरः सर्वशक्त्याश्रयः सदा त्वमनीहस्वयं ज्योति सर्वानन्दः अहो आकारहीनसत्वं सर्वविग्रहवानपि सर्वेन्द्रियाणां विषयं ज्ञानासीनेन्द्रिये भवान् सरस्वती भूता यत्स्तोत्रे यत्रिरूपणे जडीभूतो महेशश्च धर्मो विधिस्वयं पार्वती कमला राधा सावित्री वेदसूरपि वेदश्च जडता याति को वा शक्ता विपश्चिताः वयं किं स्तवनं कुर्म स्त्रीय प्राणेश्वरेश्वर प्रसन्नो भवनो देव दीनबन्धो कृपां कुरु विप्रपत्नीकृतं स्तोत्रं पूजाकाले च यत्पठे स गतिं विप्रपत्नीनां लभते नात्र संशयः श्रीकृष्णस्तोत्र संपूर्ण श्री, श्री स्वामी समर्थ नमस्कार हे कृष्णस्तोत्र जर आपल्याला आवडले तर कृपया या चॅनलला लाईक करा शेअर करा सबस्क्राईब करा आणि हो कमेंट तर नक्कीच करा तुम्हाला हे स्तोत्र ऐकून काय वाटले ते नक्की सांगा धन्यवाद